इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। मतदानतिथीनामालक्ष्य प्रमुखेषु राज्येषु निर्वाचनप्रचारः सजवं प्रचलति। अस्मिन् अवसरे शीर्षनेतारः जनसम्पर्क अभियानं सक्रियरूपेण कुर्वन्ति। पश्चिमबङ्गाले एप्रिल मासस्य 23-29 दिवसयोः भवितव्ययोः मतदानयोः पूर्वं प्रचारे तीव्रता वर्धिता अस्ति। ह्यः प्रधानमन्त्री नरेंद्र मोदी कूच बिहार नगर्याम् एकां सभां सम्बोधितवान्। अपरत्र मुख्यमंत्री ममता बनर्जी राज्ये सर्वत्र प्रचारं कुर्वती अस्ति। सममेव कांग्रेस वामपन्थिनः अन्ये च दलानि जनसभाः कुर्वन्ति। असम राज्ये अपि राजनीतिक क्रियाकलापाः तीव्राः जाताः। कांग्रेस नेता राहुल गांधी विश्वनाथ क्षेत्रे एकां सभां सम्बोधितवान्, यत्र सः भाजप प्रशासनम् अपूर्णकार्याणि आमालक्ष्य आक्षिप्तवान्। तमिलनाडु राज्ये अपि प्रचारः सजवम् अनुवर्तते। डीएमके दलस्य प्रमुखः एमके स्टालिन् स्वस्य गठबन्धन सहयोगिनां कृते प्रचारं करोति। सः एआईडीएमके दलस्य नेतारः गृहे गृहे च गत्वा जनसम्पर्कं कुर्वन्ति। प्रधानमंत्री नरेंद्र मोदी अवदत् यत् प्रशासनम् एतत् सुनिश्चितं करिष्यति यत् केरला, तमिलनाडु, कर्णाटक, आन्ध्रप्रदेश, गोवा, तेलंगाना चेत्येतेषु राज्येषु लोकसभायाः आसनसंख्यायां न्यूनता न भविष्यति। परह्यः केरल राज्ये तिरुमल्लानगरे आयोजितायां सभायां सः अवदत् यत् मिथ्यावार्ता प्रसार्यते यत् उत्तम जनसंख्या नियंत्रण कारणेन दक्षिणराज्येषु आसनसंख्या न्यूना भवेत्। श्री मोदिना आश्वासितं यत् प्रशासनं जनप्रतिनिधित्वस्य रक्षणाय वैधानिक प्रतिभूतिः अपि दास्यति। प्रधानमंत्री सर्वान् राजनीतिक दलान् प्रति समाह्वानं कृतवान् यत् ते लोकसभायां विधानसभासु च महिलाभ्यः 33% आरक्षणस्य प्रस्तावस्य समर्थनं कुर्वन्तु। अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्पेण सूचितं यत् F-15E एतस्य युद्धविमानस्य द्वितीयः अपि चालकः सुरक्षितरूपेण उद्धारितः अस्ति। इरानेन युद्धविमानं पतिते सति अस्य चालकस्य अन्वेषणं क्रियमाणम् आसीत्। श्री ट्रम्पः अवदत् यत् अयं चालकः इरान देशस्य पर्वतीय प्रदेशे बद्धः आसीत्। शिलातैल प्राकृतिक वाद्येन्धन मन्त्री हरदीप सिंह पुरी उक्तवान् यत् भारतदेशः इरान देशात् 40 देशेभ्यः शिलातैलम् आयातं करोति। अस्य क्रये वित्तसम्बद्धा कापि समस्या नास्ति। सामाजिक माध्यमेषु प्रकाशिते एकस्मिन् सन्देशे श्री पुरी सामाजिक माध्यमैः मिथ्या प्रचारान् निराकृतवान्। एषु उक्तम् आसीत् यत् वित्तीयाः समस्यायाः कारणात् इरान देशात् वाद्येन्धनस्य एकं वाहन समूहं भारतस्य वणिनार स्थलात् चीना देशं प्रति परिवर्तितः आसीत्। असौ एतान् तथ्यान् असत्यं प्रतिपादितवान्। उपराष्ट्रपतिः सीपी राधाकृष्णनः उक्तवान् यत् मानसिक शान्तेः आत्मावलोकनस्य च महत्त्वं वर्धितम् अस्ति। ध्यानमेव समग्र स्वास्थ्यस्य कुञ्जिका अस्ति। ह्यः नवदिल्ल्यां विश्व ध्यान सम्मेलनावसरे तेन उक्तं यत् ध्यानं मानसिकीम् अशान्तिं न्यूनीकरोति, एकाग्रतां वर्धयति, भावनात्मकतया सशक्तीकरणं करोति। श्री राधाकृष्णनः अवदत् यत् 47-अधिक-2000 वर्षे विकसित भारतस्य निर्माणाय देशे अनुशासितानि प्रयत्नानि आवश्यकानि सन्ति, यानि मनसः शरीरस्य आत्मनश्च सन्तुलनेन एव सम्भवन्ति। भारतीय निर्वाचन आयोगेन उक्तं यत् आगामिना विधानसभा निर्वाचनानाम् उपनिर्वाचनानां च पूर्वमतदातॄन् अन्यैः प्रलोभनैः प्रभावयितुं प्रयत्नेन सार्ध-600 कोटि रूप्य अधिकमूल्यात्मिकानां सामग्रीणां निगडनं जातम्। निगडितेषु सामग्रीषु धनानि, मादकद्रव्याणि, धातवः, निःशुल्कोपाहाराः च सम्मिलिताः सन्ति। आयोगेन एतदपि प्रतिपादितं यत् प्रवर्तन अधिकारिणाम्
अधिकारिणः सुनिश्चितवन्तः यत् निरीक्षणकाले सामान्यान् नागरिकान् प्रति न काचन असुविधा उत्पीडनं वा भवेत् इति वार्ताः। धन्यवादाः।